ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदः कृतं तेभ्यः सर्पेभ्यो नमः या यशवो यातु दानानां ये वा वनस्पतिं वृणो ये वा वटेषु सेरते तेभ्यः सर्पेभ्यो नमः इदगुं सर्पेभ्यो हविरस्तु जुष्टम् आश्लेषा येषा मुनयन्ति चेतः ये अंतरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेषा अनुयन्ति कामं तेभ्यः सर्पेभ्यो मधुमज्जुहोमि निघृष्वैरसमाहितैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रीको अग्निर्विभ्राष्टिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेन चरास्तव सुब्रह्मण्यो गुं सुब्रह्मण्यो गुं सुब्रह्मण्यो